एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीधिनं बालेन्दुविलसन्मौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिपालितं भक्तप्रियं मदोन्मत्तं वन्देऽहं गणनायकं चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशं धरं देवं वन्देऽहं गणनायकं मूषिकोत्तममारुह्य देवासुरमहाहवे योतु कामं महावीर्यं वन्देऽहं गणनायकम् यक्षकिन्नरगन्धर्वसिद्धविद्याधरैः सदा स्तूयमानं महात्मानं वन्देऽहं गणनायकं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम् गणाष्टकम् इदं पुण्यं भक्तितो यः पठेन्नरः विमुक्तसर्वपापेभ्यो रुद्रलोकं स गच्छति।